अस्तु मान्यः मङ्गलाचरणं कुर्याम। ॐ विश्वानिगयव सवितर्तुरिदानि परासुव यद्भद्रं ब्रह्म आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणा सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य स्वाध्यायं कुर्वन्तः स्मः। तत्र अस्मत्क्रमे तावत् 37 पाठः गतपाठः प्रवृत्तः, यत्र गणेशस्य 8 नामानि अस्माभिः पठितानि। विनायको विघ्नराज द्वैमातुरगणाधिपाः अप्येकदन्तहेरम्ब लम्बोदरगजाननाः इति अमुना श्लोकेन तत्र अष्टानां गणपतिनाम्नां अ, तत्र व्युत्पत्तिप्रकारः, यौगिकः अर्थः च व्याकरणदृष्ट्या अवलोकितः। इदानीं तावत् अस्माकं क्रमे अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य च 38 पाठः आरब्धो भवति मान्यः। मन्ये दर्श्यमानं फलकं भवद्भिः दृश्यमानं स्यात् इति। आं महोदय। अस्तु, इदानीं तत्र कार्तिकेयस्य नामानि पठनीयानि वर्तन्ते। 17 कार्तिकेयस्य नामानि सन्ति अग्रे। तत्र अद्य एकं श्लोकं, तत्र पद्यद्वयमस्ति, पद्यद्वये 17 नामानि दृश्यन्ते, परन्तु अद्य ततः एकं पद्यं पठामः, एकं श्लोकम्। कार्तिकेयो महासेनः शरजन्मा षडाननः पार्वतीनन्दनस्कन्दः स्कन्दः सेनानीरग्निभूर्गुहः इति। अस्य श्लोकस्य तत्र यानि पदानि अथवा सन्धिपदानि यानि दृश्यन्ते तेषां विग्रहः सरलः एव। कार्तिकेयः महासेनः शरजन्मा षडाननः पार्वतीनन्दनः स्कन्दनः सेनानीः। ईकारान्तः एष शब्दः। अग्निभूः ऊकारान्तः। गुहः अकारान्तः। क्रमशः पश्यामः। तत्र कार्तिकेयः इति प्रथमः शब्दः दृश्यते। तद्विषये विग्रहः उच्यते। कृत्तिकानामपत्यम्। अत्र टङ्कण दोषकारणात् एकतकारः एव कृतिका इत्यत्र दृश्यते। एकतकारः कृत्तिका कृत्तिका। अत्र द्वितकारता अपि। प्रकारद्वयमस्ति। आम् आम्, अस्ति कृत्तिका। अस्ति आम्, कृत्तिकानाम् अपत्यम्। तत्र पुराणेषु विशिष्य ब्रह्मवैवर्ते गणेशखण्डे, ब्रह्मवैवर्तपुराणे गणेशखण्डे
कथं सः कृत्तिकानामपि अपत्यम् इति उच्यते। तद्विषये विवरणम् अस्ति, विस्तरेण तत्र द्रष्टव्यम्। कृत्तिका इति नक्षत्रविशेषः अपि अस्ति। अ, अत्र किम् ऐतिह्यं तदर्थं तु अ, तत्र पुराणमेव अवलोकनीयम् इति अहं चिन्तयामि। भवन्तः तां कथां भवत्सु कोऽपि जानाति चेत् वक्तुं शक्नोति। यद्यपि सः पार्वतीनन्दनः तु अस्ति एव, शिवस्यापि पुत्रः सः परिगण्यते, परन्तु कदाचित् कस्यचित् जन्मनि पितरौ विहाय अन्येपि हेतवः भवन्ति। यथा गणेशः कथं द्वैमातुरः भवति, वयमपि सर्वे त्रैमातुराः वा चातुर्मातुराः वा पाञ्चमातुराः वा भवामः कदाचित्। इदानीं यस्याः गर्भात् जन्म प्राप्तं सा एव माता इति न, कदाचित् जन्मनः उत्तरमपि अस्माकं पोषणे यस्याः योगदानं भवति सा सर्वापि माता एव भवति। तत्र यदि कदाचित् जन्मसमये समयेन मातुः सकाशात् अथवा क्लेशवशात् वा क्षीरं न प्राप्नोति शिशुः, तर्हि गोः क्षीरं पातव्यं भवति। अथवा गृहे काचित् मातृश्वसा वा पितृव्या वा तस्याः क्षीरं पीत्वापि बालः वर्धते। अतः एवं रीत्या बह्व्यः मातरः भवितुमर्हन्ति। अत्र पौराणिकः प्रसङ्गः कः सः द्रष्टव्यः। इमाः कृत्तिकाः काः? हम्म, अत्र व्याख्यात्र स्पष्टतया न उक्तं। भवन्तः जानीयुः चेत् वक्तुं शक्नुवन्ति, अथवा पुराणं द्रष्टव्यं तावदेव। तर्हि अत्र कृत्तिका इति शब्दात् स्त्रीभ्यो ढक् इति एतेन सूत्रेण अपत्यार्थे ढक् प्रत्ययः भवति। कृत्तिका ढक्, ढकः कित्वात्, किति च इत्यनेन आदिवृद्धिः भवति। कृ इत्यत्र यः ऋवर्णः, तस्य ऋवर्णस्य स्थाने आ इति वृद्धिवर्णः उरण्रपरः इति परिभाषया रपरः सन् प्रवर्तते। आर् इति वृद्धिः भवति। अतः कार्तिका ढकारस्य आयने यीनि यः फडघजघं प्रत्ययादीनाम् इत्यनेन ए आदेशः कार्तिका एया। ततः ककारोत्तरवर्तिनः आकारस्य लोपे कार्तिक् एय, कार्तिकेय विभक्तिकार्ये कृते कार्तिकेयः इति रूपं सिद्धं भवति। श्लोके तु सन्धिकार्यवशात् ओकारः श्रूयते। कार्तिकेयस् सु सु कार्तिकेयस् महासेन, तदा तथा रुत्वम् उत्वं नाम ससजुषोरुः हसि च इत्यादिकं भवति। तत् भवन्तः जानन्ति एव। अपरं नाम महासेनः इति। अपि च कृत्तिका इति शब्दविषये कदाचित् नक्षत्रनामसु पार्थक्येन परिगणनं भविष्यति यदि, तर्हि अग्रे विस्तरेण वक्ष्यते। तत्र कृति छेदने तस्य कृत् इति अवशिष्यते। तस्मात् धातोः औणादिके तिकन् प्रत्यये अयं शब्दः सिद्धः भवति। यथाक्रमं यदि अग्रे आगच्छेत् तदा द्रक्ष्यामः। महासेनः इत्यत्र उच्यते महती सेना यस्य इति। सः सेनावान् अपि अस्ति। महासेनो महासैन्ये स्कन्देऽपि इति प्रक्षिप्तश्लोकः कश्चन दृश्यते मध्ये। परन्तु प्रक्षिप्तश्लोके तु अस्ति एव उपरि, मूले अपि तस्य नाम महासेनः इति परिगणितः अस्ति एव। महती सेना, पूर्वपदं महती इति अस्ति, सेना इति उत्तरपदमस्ति, बहुव्रीहिः अस्ति। अनेकमन्यपदार्थ इत्यनेन बहुव्रीहिः समासः भवति।
ततः समास प्रक्रियायाः यानि कार्याणि तानि अत्र भवन्ति। तानि कानि? प्रकृते पुंवदभावः भवति पूर्वपदस्य। स्त्रियाः पुंवदभाषितपुंसगादनौ स्त्रियामपूर्णे प्रियादिषु इति एकं सूत्रम् अस्ति सुदीर्घम्, अष्टाध्याय्यां पुंवदभावप्रकरणस्थम्। तेन प्रकृते स्त्रीप्रत्ययान्ते सेना इति शब्दे परतः पूर्वं विद्यमानस्य स्त्रीप्रत्ययान्तस्य अथवा स्त्रीलिङ्गे विद्यमानस्य महति इति शब्दस्य पुंवदभावः क्रियते। पुंवदभावे जाते प्रकृते उगिदन्तलक्षण नीपः निवृत्तिः भवति। महती इत्यत्र यः नीप् अस्ति खलु, तस्य निवृत्ति अथवा यः कोऽपि स्त्रीप्रत्ययः अस्ति ङी रूपेण, तस्य निवृत्तिः भवति। निवृत्तिः भवति चेत् तर्हि सुब्लुकः अनन्तरं महान् इति पुंवदभावः जायते खलु, तत्र यः मूलशब्दः कः महत्, सः स्वीक्रियते। तदिदं सर्वं पुंवदभाववशादेव। पुंवदभावः यदि न स्यात् तर्हि तु महती इति तथैव श्रूयेत यथा अस्ति, परन्तु पुंवदभाववशादेव अत्र महत् इति लभ्यते। महत् यद्यपि पुल्लिङ्गे न भवति, पुंलिङ्गे तु महान् इति भवति, परन्तु समासप्रक्रियायां तत्र विभक्तेः लुकः कारणात् विभक्तिसम्बद्धानि कार्याणि न भवन्ति, नुम् अथवा उपधादीर्घः अधिकम्, अतः महत् इति अवशिष्यते। महत् सेना इति जाते ततः परं आत्वं भवति तकारस्य। आन् महतः समानाधिकरण जातीययोः आन् महतः समानाधिकरण जातीययोः तेन सूत्रेण तकारस्य आत्वं भवति। मह आ सेना, अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः भवति। महासेना, महासेना इति। ततः गोस्त्रियोरुपसर्जनस्य इत्यनेन उपसर्जनस्य नाम बहुव्रीहौ गौणस्य सेना इति शब्दस्य आबन्तस्य अपि ह्रस्वः भवति। सेना आकारस्य अकारादेशः ह्रस्वत्वेन तत्र आगच्छति। सेना इति सिद्ध्यति। ष्यबन्धने इति धातोः शोपदेशः धातुः, तस्मात् अमुणादिके न प्रत्यये कृते गुणादिकं कृत्वा सेन इत्यस्मात् टापि सेना इति शब्दः सिद्धः भवति। अग्रे पृथक्तया सेनापर्यायेषु सेनाशब्दः यदा पठिष्यते तदा अस्य विषये मूले चर्चा करिष्यते। एवं महासेनः इति शब्दविषये अवगन्तव्यम्। नमस्कारः महोदय। आम्, संशयः अस्ति, पृच्छामि वा? वदतु। सेना इत्यस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वत्वं भवति पूर्वं, तस्मात् उणादिप्रत्ययेन दीर्घः भवति वा? न न तदेव उक्तम्। न न, आदिप्रत्ययस्य तु मया तत्र उल्लेखः पृथक्तया सेना शब्दस्य व्युत्पत्त्यर्थं कृतः। ओ नाम सेना, अस्तु अस्तु नाम अस्तु। ष्ञ एतस्य सी अवशिष्यते। सी धातोः बन्धनार्थकः नक् प्रत्ययान्तः सेना शब्दः सिद्धः भवति। सेना शब्दः न, अत्र महती सेना यस्य इति विग्रहः कृतः खलु बहुव्रीहौ। अस्तु महतीसु सेनासु इति अलौकिकविग्रहः कृतः। अनेकमन्यपदार्थ इत्यनेन समासः कृतः। प्रातिपदिकसंज्ञा सुबुलुक् पुंवदभावः आत्वं, नाम महते तस्य तकारस्य आत्वं। मह आ सेना, तदनन्तरं मह आ, अनयोः सवर्णदीर्घः महासेना। तदनन्तरं सेना इत्यत्र विद्यमानस्य आकारस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः करणीयः, क्रियते। महासेन इति जायते पुल्लिङ्गे। अस्तु अस्तु अवगतम्। ततः विभक्तिकार्ये कृते महासेनः इति रूपं सिद्धं भवति। स्पष्टं वा? आं महोदय, अवगतम्, धन्यवादः। महोदय इत्युक्ते महोदय यदि बहुव्रीहिसमासे उत्तरपदं हम्म। अ, स्त्रीत्वं आम्। बोध्यते तर्हि महोदय गो स्त्री उपसर्जनस्य इति सूत्रेणेव तत्र ह्रस्वं स्यात् महोदय। हम्म।
हाँ, स्त्री यदि प्रत्यय। यदि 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 महोदय तत्र काचित् समासान्त प्रत्यय नास्ति। हाँ, समासान्तः अत्र न कृतः अस्ति। अत्र नास्ति न महोदय। किन्तु महोदय यदि नास्ति तर्हि उत्तरपदं यदि स्त्रीलिङ्ग् लिङ्ग् सूचयति तर्हि हम्म। महोदय तस्य ह्रस्वं गोस्त्रीय उपसर्जनस्य इति सूत्रेण एव न महोदय? आमाम्, तत्र अस्तु। गोस्त्रियोरुपसर्जनस्य इत्यत्र स्त्रियोः, स्त्रीशब्देन स्त्रीप्रत्ययाः गृह्यन्ते, अतः आम्। प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति न्यायेन सेना इति टावन्तः शब्दः अत्र गृहीतः भवति, तस्य ह्रस्वः गोस्त्रियोरुपसर्जनस्य इत्यनेन। अस्तु, धन्यवादः। उपसर्जनसंज्ञा अपि प्राप्नोति परन्तु पूर्वनिपातः न प्राप्नोति इति एव विवक्षास्ति। तथा न न न, अत्र पूर्वनिपातव्यवस्था भिन्ना। बहुव्रीहौ बहुव्रीहौ तु पूर्वनिपातः उच्यते। यतोहि गोस्त्रीयोरुपसर्जनस्य इति कार्यद्वयं करोति आहा, किल। तत्र उपसर्जनं भिन्नं, तत्र उपसर्जनं नाम गौणम्। ओ एवम्, हा, अस्तु। Mhm. प्रकृते बहुव्रीहौ पूर्वनिपातार्थं तु भिन्ना व्यवस्था अस्ति, सप्तमी विशेषणे बहुव्रीहौ इत्युच्यते। बहुव्रीहौ सप्तम्यन्तं यत्पदं विशेषणं च यत्पदं तत् प्राक् प्रयोज्यं, तस्य पूर्वप्रयोगः भवति। महती सेना इत्यत्र महती इति विशेषणम् अस्ति, अतः तस्य पूर्वप्रयोगः भवति। इति उत्सर्गः। अपवादाः बहवः सन्ति, वार्तिकैः उच्यन्ते ते। तेषु यथा कालं कदाचित् पूर्वं चर्चिताः अपि अग्रेपि आगमिष्यन्ति, यथा गड्वादिभ्यः परासप्तमी इत्यादिकं सर्वम् अस्ति। अथ गोस्त्रीयोरुपसर्जनस्य इत्यत्र तु उपसर्जनं भिन्नम् अस्ति, तस्य तस्य गौणम् इत्यर्थः। तत्र त्रिधा उपसर्जनत्वं श्रूयते पाणिनीये। एकं तु प्रथमानिर्दिष्टं यद् भवति तत् समासे उपसर्जनं भवति, प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन। तथा एकविभक्तिचापूर्वनिपाते तत्र नियतविभक्तिकत्वं यस्य वर्तते तस्यापि उपसर्जनत्वं भवति इति। पुनः उपसर्जनं नाम गौणम्, अनुपसर्जनात् इत्यादिषु अधिकारसूत्रेषु तत्र उपसर्जनशब्दः गौणार्थे प्रयुज्यते। एवं खलु महोदय? आं महोदय, हम्म, धन्यवादः। अस्तु। ततः शरजन्मा इत्यस्ति। हम्म, शरजन्मन् इति नकारान्तशब्दः, यथा राजन् शब्दस्य रूपाणि भवन्ति खलु, राजा राजानो राजानः, तद् शरजन्मा शरजन्मानो शरजन्मानः इत्येवं रूपाणि भवन्ति। अस्य कोऽपि तत्र बृहती कापि व्युत्पत्तिः न उक्ता वर्तते, विग्रहः प्रदर्शितः अस्ति तावदेव। शरेषु जन्म अस्य बहुव्रीहिः आश्रितः वर्तते। तत्र श्रृ धातोः, अहिंसार्थकात् श्रृ धातोः अप्रत्ययान्तः शरशब्दः सिद्धः भवति। तद् यथाक्रमम् अग्रे पठिष्यते, बाणः इत्यर्थः। आ, जन्म इति तु तद् जनी प्रादुर्भावे इति धातोः मनिन् प्रत्यय, मनिन् इति औणादिकप्रत्ययः भवति, तत्प्रत्ययान्तः जन्मन् इति शब्दः सिद्धः भवति। बहुव्रीहिरेव अत्रापि। अ, शरेषु जन्म अस्य, अत्रापि पश्यन्तु सप्तम्यन्तम् अस्ति शरेषु, अतः अस्य सप्तमी विशेषणे बहुव्रीहौ इत्यनेन पूर्वनिपातः भवति। सुब्लुक् समासः सुब्लुक् इत्यादिकं कृत्वा शरजन्मन् इति जायते। ततः राजन् एतस्मात् यथा वयं विभक्तिकार्यं कुर्मः, उपधा दीर्घादिकं सुलोपः नलोपः इत्यादिकं सर्वं तद्वत् प्रकृतेपि राजा इतिवत् शरजन् इति रूपं सिद्धं भवति। शरेषु जन्मनः नाम कार्तिकेयस्य शरेषु जन्मनः का कथा, तदर्थम् ऐतिह्यं द्रष्टव्यम्, अर्थात् इतिहासः अवलोकनीयः। स च पुराणेषु लभ्येत लभ्यते एव।
षडाननः एवमस्ति। सापि एका विशेषता अथवा वैशिष्ट्यमस्य वर्तते। षड् आननान्यस्य अत्रापि बहुव्रीहिरेव। अ, तत्रापि नाम वस्तुतः सर्वत्रापि तत्र प्रसङ्गः अथवा कथा काचित् भवत्येव। किमर्थमस्य षट् न दर्शन तत्र किमिति चेत् आननानि आननानि नाम मुखानि वर्तन्ते इति। आननं तु तत्र आङ् उपसर्गपूर्वकात् अनधातोः ल्युडन्तः शब्दः भवति, अग्रे साधयिष्यते। षड् इत्यत्र मूलप्रातिपदिकं शश् इति भवति। श अव्युत्पन्नम् एतत्। संख्यावाचकः शब्दविशेषः। तर्हि शश आननानि, षकारस्य जष्त्वं भवति डकारः। षड् आनन आनन षडानन विभक्तिकार्ये कृते षडाननः इति प्रयोगः सिद्धः भवति एव, नास्ति क्लेशः तत्र इति चिन्तयामि। पार्वतीनन्दनः इति उच्यते। पार्वत्याः नन्दनः इति। पर्वतस्य पुत्री इत्यर्थे पर्वतशब्दात् अपत्यार्थके अणि तत्र पार्वत इति शब्दः सिद्ध्यति। ततः अण्णन्तत्वात् ङीप् टिड्ढण इत्यादिना पार्वत इ पार्वती पर्वत च शब्दः पर्वपूरणे इति धातोः औणादिके अतच् प्रत्यये साधितः दृश्यते। अग्रे पर्वतपर्यायेषु यदा आगमिष्यति तदा द्रक्ष्यामः। तस्याः नन्दनः एषः वर्तते। नन्दयति इति नन्दनः, नाम आनन्दं ददाति सः नन्दनः भवति, पुत्रः इति भावः। तर्हि तत्र नन्द इति धातोः इदित् अस्ति सः धातुः। नदी टु नदी नन्द नुमागमः भवति, नन्द इति भवति। ततः आम् णिजन्तः भवति एषः। हेतुमतिचैतन्येन णिच् भवति। नन्द इ नन्दी। ततः नन्दिग्रहिपचादिभिः णिन्यचः इत्यनेन अच् भवति, तस्य अ अवशिष्यते। हा अच् न ल्यु ल्यु इति प्रत्ययः भवति। ल्योः यु अवशिष्यते, तस्य अनादेशः योरनाकौ इत्यनेन भवति। अतः नन्द अन नन्दन विभक्तिकार्ये कृते नन्दनः इति सिद्ध्यति। स्कन्दः स्कन्दति। तत्र अ, स्कदि इति इदित् धातुः, अथवा पृथक्तया तत्र स्कन्द इत्यपि धातुरूपा। एकवारं पश्यामि यदि स्यात् वा इति। धातुपाठः महोदय सौत्र धातु अपि अस्ति सकाम। स्कन्द भवितुमर्हति। सौत्रः अपि भवितुमर्हति। क्षणमेकम्। स्कुन्द स्कन्द स्कन्दिर्गतिशेषणयोः सौत्रात् भिन्नः अपि दृश्यते। स्कन्दिर स्कन्दिर गत्यर्थकः शोषणार्थकः च। अतएव तत्र कल्पद्रुमकारः प्रायः शोषयति दैत्यान् स्कन्दते उत्प्लुत्य गच्छति, अथवा स्कन्दति अर्थात् शोषयति दैत्यान्। दैत्यानां शोषणं करोति। दैत्यानां शोषणं नाम तेषां मारणं। शोषणं नाम तत्र यथा वस्त्राणां तन्त्र्यां संस्थाप्य आतपे शोषणं कुर्मः, स एव सर्वात्मना अर्थः न, परन्तु
कस्यचित् कृते पीडादानं, कस्यचित् विनाशः करणीयः चेत् सः अपि शोषणं भवति। अतः स्कन्दिर इति, स्कन्दिर इरित् अस्ति एषः धातुः स्कन्दिर। इर इतसंज्ञा वाच्या इत्यनेन इर इति एतावतः भागस्य इतसंज्ञया लोपः भवति, स्कन्द इति अवशिष्यते। नन्दिग्रहिवचादिभिर्न च इत्यनेन अच् भवति स्कन्द अस्कन्द, विभक्तिकार्ये कृते स्कन्दः स्कन्दौ स्कन्दाः इत्येवं रूपाणि अत्र भवन्ति। समीचीनम्। ततः अग्रिमं नाम पश्यामः। आम्, सेनानीः, सेनानीः, सेनानी इति तत्र ईकारान्तः शब्दः भवति। तस्य व्युत्पत्तिं पश्यन्तु। सेनां नयति, एवं खलु? नाम तत्र अणीय प्रापणे इति धातुः अस्ति खलु। तत्र सेना इति कर्मण्युपपदे णीय णोनः इत्यनेन णी एतस्य णकारस्य नकारः भवति। सेना, सेना अम् नी इति एतस्मात् क्विप् इति प्रत्ययः भवति सर्वलोपि। हम्म? समग्रं सूत्रम् अत्र किञ्चित् सूत्रांशः दत्तः अस्ति। सत्सु द्विषद्रुहयुज, सत्सु द्विषद्रुहयुज, न द्रुह पुनः दुह अपि अस्ति खलु तत्र। सत्सु द्विषद्रुह दुह युज विद विदु चिरजिनीराजमुपसर्गे विद्युत्। एवं सुदीर्घं सूत्रं भवति तत्र। नि पश्यन्तु, क्रमशः ध्यानेन सूत्रं यदि पठामः, सत्सु द्विष द्रुह दुह युज वेद भेद छेद जि, जि जये, तदनन्तरमस्ति नि, अर्थात् णीय प्रापणे। तदनन्तरम् अन्तिमः अस्ति तस्मिन् सूत्रे धातौ, धातुः राज, राजाम् इत्युक्तं खलु, राजृदीप्तौ। उपान्तिमः धातुः सूत्रे पठितः णि इति, अतः क्विप् भवति, कर्तृर्थे क्विप् भवति। क्विप् च सर्वलोपि प्रत्ययः अस्ति, तद्वयं जानीमः एव। हलन्त्यं लशक्व तद्धिते वेरप्रत्यस्य इत्यादिकं सर्वमुपयुज्य तस्य सर्वात्मना लोपः क्रियते। सेनानी स्यात् पुमान्, कार्तिकेये सेनापतौ पुमान्। परन्तु अत्र कथं विसर्गं विना लिखति एषः? विसर्गः तु अत्र भवेदेव खलु, सेनानीः इति। यतः ईकारान्तः शब्दः एषः, अत एव अत्र सेनानीरग्निभू इति, नाम र र तत्र श्रूयते। नाम पृथक् यदा वदिष्यामः तदा रेफस्य विसर्गे सति सेनानीः इति भविष्यति इति भावः। समीचीनम्। एषः प्रक्षिप्तश्लोकः इति अनुभूयते। यतः यदि कस्यचन अन्यस्य कोशस्य स्यात् तदा तु रेफरेन्स् दीयते व्याख्यात्र। अग्निभूः इति तत्र तद्विषये कथयति। अग्नेः भवति, भुवः संज्ञान्तरयोः इत्येव खलु। सूत्रपाठ भुवः, हा सम्यगेव उक्तम्। भुवः संज्ञान्तरयोः किं कथयति? भवतेर्धातोः संज्ञायामन्तरे च गम्यमाने क्विप् प्रत्ययः भवति। आम् आम्, अस्तु, संज्ञा अस्ति एव अत्र, अतः तत्र पश्यन्तु इति क्विप् इत्युच्यते। तर्हि अग्नेः भवति, अग्नेः इति उपपदे सति पञ्चम्यन्तम्, अत्र एतद् ग्राह्यम् उपपदम्। तर्हि तत्र अग्नि इति उपपदे, पञ्चम्यन्ते उपपदे सुब्लुक् व्यवस्थया ङसि तु गच्छति। तत्र
भूधातोः क्विप् प्रत्ययः भवति भुवः संज्ञान्तरयोः इति सूत्रेण सर्वलोपः तस्य भवति क्विप् च कृत् अतः कृदन्तत्वात् प्रातिपदिकसंज्ञा भवति कृत्तद्धितसमासाश्च इत्यस्य यथा सेनानी इत्यत्र तद्वदेव अग्निभू विभक्तिकार्ये कृते सुप्रत्ययः तस्य ऋत्व विसर्गे इत्यादि सति अग्निभूः इति सिद्ध्यति ततः अग्निशब्दः तु अग्निपर्यायेषु अग्रे पठिष्यते अगिगतौ इति धातोः अङ्गेर्नलोपश्चेति नलोपश्च नाम अग्निधातोः अगिधातोः नुम् आगतः भवति खलु तस्य नुमः लोपः भवति निप्रत्ययः च क्रियते तत्सर्वम् अग्रे आगच्छेत् अग्निशब्दः साध्यते अग्नेः कथं जातः एषः तत्रापि पौराणिकप्रसङ्गः मृग्यः नाम अन्वेष्टव्यः गुहः इत्यपि अस्ति मान्यः हम्म? गुः संवरणे इति अस्ति खलु धातुः गूहति अर्थात् रक्षति सेनां सेनायाः रक्षणं करोति संवरणं रक्षणं संरक्षणम् युगपदज्ञा प्रीकिरः कः एवं भवति सूत्रं तेन कप् प्रत्ययः भवति कित् एषः अस्य अवशिष्यते ऊदित् च एषः धातुः कप् प्रत्ययस्य कित्वात् पुगन्तलघुपदस्य च इत्यनेन उपधा गुणः अपि न भवति अन्यथा गोहः इति स्यात् गुहः षाण्मातुरे गुहा सिंहपुच्छ्यां च गर्ते च प- पर्वतादेश्च कन्दरे इत्यादिकं तत्र प्रक्षि- प्रक्षिप्तश्लोके अपि पर्यायशब्दाः परिगणिताः दृश्यन्ते तर्हि सेनायाः रक्षकत्वात् एषः गुहः अपि अस्ति इति येषां पदानां तत्र विशेषः अस्ति मान्यः अवशिष्टानि पर्यायपदानि अग्रिमे पाठे पठिष्यामः अद्यतनपाठे कोऽपि प्रश्नश्चेत् वदन्तु मान्यः महोदय तत्र किमस्ति एकनिमिषः शरजन्म शरजन्म शर इति कुशः अपि अस्ति किल हा ग्रास् कुशार्थः स्यात् यदि हा तथापि कुशार्थः एव अस्ति यतोहि तत्र कार्तिकेयस्य जन्मः कुशेषु एव भवति तत्र आम् अग्निदेवः प्रथमं स्वीकृत्य अग्निर्भवति अग्निदेवः तत्र वीर्यशक्तिं तत्र सोढुं न शक्नोति तस्मात् सः समुद्रे पातयति तस्मात् समुद्रात् शरेषु गच्छति तस्मात् शरेषु शरात् तत्र शरेभ्यः कृत्तिकाः मातरः स्वीकुर्वन्ति ताम् आम् अतः तत्र षट् कृत्तिकाः सन्ति तत्र ओहो कार्तिकेयस्य स्वीकृत्य पालयन्ति पोषयन्ति च अतः तत्र कार्तिकेयः इति प्रसिद्धः नाम तस्य एवमेवम् अन्य उत्तमं बहु उत्तमं अस्तु पौराणिकीं कथां भवती ज्ञापितवती महन्तः धन्यवादः हा, यतः पुराणानि मया न पठितानि अतः एतेन ममापि ज्ञानवर्धनं जातं महान्तो धन्यवादः मन्ये अस्तु धन्यवादः महोदय अत्र निष्कर्ष एवम् अस्ति महोदय स्त्री प्रत्ययान्त शब्द यदा उपसर्जनत्वं प्राप्नोति आम् तर्हि प्रकारद्वयं प्राप्नोति महोदय एकं तु गौणत्वेन अपरं तु एक विभक्ति च पूर्वनिपाते इति सूत्रेण एवं महोदय अपूर्व निपाते अपूर्वनिपातः अपूर्वनिपाते इत्युक्ते एकं तु गौणत्वेन उपसर्जनत्वं प्राप्नोति अपरं तु सूत्रेण प्राप्नोति आम् आम् सत्यम् एवम् एवम् अस्ति चेत् तर्हि यदि प्रसङ्गः अस्ति तर्हि ह्रस्वत्वं विधीयते आम् गो स्त्री उपसर्जने इति सूत्रे एवं महोदय यदा आम् यदा सः उपसर्जनीभूतः भवति नाम गौणः यदा भवति तदा आम् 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 यदा गौण भवति तर्हि सः ह्रस्वत्वं आम् आम् प्राप्नोति तथैव अस्तु महोदय धन्यवादः महोदय वंशी महोदय किमपि वदति पुनः आं महोदय तत्र बहुव्रीहिसमासे पदद्वयमपि गौणत्वं भजते वा हा सत्यं यतः अन्यपदार्थप्रधानता भवति खलु
कुत्रापि पठितं मया तत्पुरुषे तु उत्तरपदस्य प्राधान्यम् अस्ति, परन्तु बहुव्रीहौ तु पदद्वयोः अपि गौणत्वम् अस्ति, यतोहि अन्यपदार्थस्य प्राधान्यम् अस्ति इति कारणात्। आमां पदद्वयस्य क्वचित् कस्यचित् पदस्य प्राधान्यमपि भवति। तद् भवती अद्यत्वे कौमुदीकक्षायां शृण्वती अस्ति, तत्र तद्गुणसंविज्ञानः बहुव्रीहिः। ओ एवम्, अस्तु अस्तु तत्र अस्तु महोदय। सर्वशब्दः अन्यपदार्थत्वेनापि परिगण्यते, अत एव सः हा, संज्ञाकोटौ सत्यं प्रविशति। सत्यम्। एवमपि अस्ति, परन्तु उत्सर्गः तु अयमेव यः भवत्या उक्तः। महोदय महोदय प्रायः यदि विशेषण विशेष्य भाव अस्ति हम्म। तर्हि महोदय प्रधानता तो विशेष्यस्य एव न महोदय। हाँ। तो तर्हि महोदय बहुव्रीहि समासो प्रायः विशेषण पूर्वपदं न महोदय। महोदय अस्मिन् समासे अत्र यः अस्ति महोदय, अ, यथा महासेना अस्ति महोदय, अत्र महती सेना हाँ। यस्य सः, अत्र प्रधानता कस्य महोदय, सेना उत महती। विग्रहवेलायां तु सेना इति विशेष्यपदस्य एव प्राधान्यं विग्रहे। विग्रहे। समासे तु उभयोः अपि न। समासे तु कार्तिकेयस्य प्राधान्यं, यथा अन्यपदार्थः कार्तिकेयः अत्र। अस्तु, तो समासे कार्तिके के इति शब्दस्य प्राधान्यम् अस्ति चेत् नैव नैव सेना। नैव नैव। हाँ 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 हाँ, समासस्य, समासेन समासस्य। हाँ, समासस्य तस्य प्रधानता चेत् महोदय सेना इति यः समस्यमानं पदम् अस्ति तस्य उपसर्जनत्वम् अस्ति। आमामां, यतः गौणः खलु सः। हाँ, गौण, अतः अतः तत्र पुंवद्भावः वर्तते। न न न, ह्रस्वः। पुंवद्भावः तु भिन्नः हाँ, प्रसङ्गः। न, पुंवद्भावः तु पूर्वपदे, हाँ, उत्तरपदे ह्रस्व। ह्रस्वविधानम् एव एव हाँ, अस्तु अस्तु, अवगतं महोदय, अवगतम्। एव। समीचीनं। तर्हि अन्यः कोऽपि प्रश्नः? भवन्तः तत्र समूहे उत्तमां चर्चां कुर्वन्ति, तत्र समाधानानि जायमानानि भवन्ति, अतः अहं पठित्वा पुनः न वदामि किमपि। अ, अतः यदि किमपि विसङ्गतं तत्र पश्येयं, सिद्धान्तविरुद्धम् अथवा तथा, तर्हि अवश्यं वदिष्यामि। परन्तु भवन्तः उत्तमां चर्चां तत्र कुर्वन्तः सन्ति, तदर्थं साधुवादः। आचार्य, तत्र समाधानं या चर्चा गणे जाता तस्य समाधानम् इत्युक्ते तत्र हेत्वर्थे वा करणार्थे वा इत्यस्मिन् विषये समाधानं प्राप्तं खलु? प्रयत्नात् तत्र समाधानं न प्राप्तं। प्राप्तवान् खलु भवान्? इत्युक्ते महोदय, महोदयस्य कथनस्य आशा अस्ति महोदय, हा। आम्। प्राप्त इति हेतु अर्थे अस्ति, अपि च करणम् इत्यर्थे अस्ति। एकक्षणम् एकक्षणम्। हा, किञ्चित् श्रुतं पीडयति। श्रुतं नाम छीङ्क्। अस्तु, हा, किमिति पुनः उच्यतां? रजनीश् जी किम् उक्तवान्? महोदय एव उक्तवान् महोदय, यः प्रश्नः पृष्टः। पुनः वदतु। सूत्रं तु तत्र हेत्वर्थे अस्ति, परन्तु महोदयस्य भावः किम् इति चेत् तत्र हेत्वर्थे नास्ति, करणार्थे अस्ति। अतः तत् सूत्रं तत्र न उपयोक्तव्यम् इति तस्य मतम्। तत्र आदौ आसीत् श्लोके प्रयत्नात् इति पदस्य प्रयोगः कृतः, यत्र पञ्चमी विभक्तिः अस्ति। तत्र प्रथमः प्रश्नः अस्ति केन सूत्रेण तत्र पञ्चमी विभक्तिः इति, प्रयत्नात् इत्यस्य को अर्थः, प्रयत्नेन इति भवेत् किल इति। तत्र करणार्थः भवतु, न तु हेत्वर्थः इति मम अभिप्रायः। एवमेवमेवं। नाम, तर्हि करणार्थः कथं साधितः भवद्भिः मान्यः? करणार्थः चेत् तत्तु साधकतमं तदेव सूत्रम्। न, न, तर्हि करणार्थः कथं साधितः इति वा? तृतीया कथं तत्र वारिता? तृतीया कथं वारिता इति?
तत्र तृतीया एव भवेत् इति मम अभिप्रायः, किन्तु श्लोके एवम्। पञ्चमी अस्ति। अस्तु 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 अस्तु, हा हा। श्लोके पञ्चमी अस्ति। पञ्चमी चेत् तत् करणार्थे न भवति, हेत्वर्थे एव भवति। हा तर्हि श्लोके कः अभिप्रायः, हेत्वर्थे वा करणार्थे वा इति हा प्रश्नः। हा हा। तद् इदानीं यदि तु करणार्थः तत्र उच्यते तर्हि तु पञ्चमीकरणार्थे प्रायः न दृष्टा खलु। आम् सत्यम्। तर्हि इदानीं कविना यदि पञ्चमी प्रयुक्ता तर्हि तत्र पञ्चम्याः साधुत्वस्य समाधानानि तत्र उपायाः ये वर्तन्ते ते उक्ताः एव खलु। हेत्वर्थे पञ्चमी भवति तत्तु अस्ति एव खलु, हा, ज्ञायते खलु। हेत्वर्थे पञ्चमी तु सिद्धमेव, किन्तु तत्र युज्यते वा हेत्वर्थे प्रयत्नशब्दः विहितः वा तस्मिन् श्लोके हा इति। यतोहि तत्र साधनम् उच्यते, हम्म प्रयत्नात् प्रयत्नं कृत्वा प्रयत्नेन हा न सा तत् एवं दशा भवति, प्राप्तव्या विवक्षातः इति। कारकाणि भवन्ति इति नियमात्। तत्र जहि हननक्रिया खलु, जहि इति। आम् सत्यम्। त्यज हननक्रियायां इत्यर्थः। हननक्रियायां प्रयत्नः अपि कारणं भवितुमर्हति। यतः प्रयत्नः न कृतश्चेत् तत्र विवक्षाधीनं भवति। तत् प्रयत्नः न कृतश्चेत् तस्य मारणं न भवति इति, हननक्रिया न सम्भवति इति। अतः यदि प्रयत्ने तत्र कारणविवक्षा अस्ति, हेतुविवक्षा अस्ति यदि, तर्हि पञ्चमी सिद्धा, अनुशासनं तत्र भवत्येव। ल्यब्लोपे करणाधिकरणयोः इति किमपि उक्तवान् खलु रजनीश् जी। महोदय यदि वाक्ये हाँ लेबन् हाँ तत्तु उच्यतु उच्यतु। हाँ तदपि उत्तमः एव उपायः सः। एतत् सः प्रासादम् उपायः आरुह्य, अपि अस्माभिः तत्र हाँ लक्षितः। प्रासादम् आरुह्य प्रेक्षते, प्रासादात् प्रेक्ष्यते इति खलु। तर्हि ल्यब्लोपः तत्र भवति, पुनः करणपञ्चमी लभ्यते एव खलु एषः ल्यब्। तत्र तर्हि मूलं किं भवेत्, प्रयत्नं विधाय। सम्यगेव ल्यब् उक्तवान्। लोपे प्रयत्नात् इति वा। सम्यगेव उक्तवान्। प्रयत्नं विधाय जहि, विधाय इति लेबन्तं तल्लोपे सति पञ्चमी, सोऽपि एकः उपायः भवितुमर्हति। सम्यगेव अस्ति। अस्तु आचार्य। आम्, उत्तमा चर्चा, उत्तमा चर्चा, समीचीनम्। अन्या कापि चर्चा? तर्हि मङ्गलाचरणं कुर्मः। आशीर्वचनम् इति पदस्य तु तत् समाधानं तत् प्राप्तं। सम्यक् उक्तं, सम्यक्, तदपि आम्। सम्यक् उक्तम्, उत्तमम्। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीरा सश्रियेषामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे 38 एष पाठः स्वर्गवर्गस्य प्रथमकाण्डस्य सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः।